वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्माभिः यदा आरभ्य सूत्राणि आलोचितानि तत्र सर्वादौ आदिरन्तेन सहित इति सूत्रं दृष्टम्। तेन सूत्रेण प्रत्याहारनिर्माणं भवति इति अस्माभिः दृष्टम्। तद तदनन्तरम् अस्माभिः अत्र कानिचन सूत्राणि स्तनपाठे आलोचितानि तानि यथा उपदेशे जननासिक इत् हलन्त्यं न विभक्तौ तस्माः आदिर्यीटुडवः शः प्रत्ययस्य च्यूटु लशक् पतन्ते तस्य लोपः इति एतावन्ति सूत्राणि आलोचितानि। अत्र सारांशेन संक्षेपेण इदं विवक्ष्यामि यत् उपदेशेषु उपदेशः के इति चेत् धातुसूत्रगुणोनादि वाक्यलिङ्गानुशासनम् इदं स्मर्तव्यं। वाक्यलिङ्गानुशासनम् आगमप्रत्ययादेशः उपदेशः प्रकीर्तितः। इतोपि एकः श्लोकः आयाति परन्तु अनेन कार्यं सिद्ध्यति, चिन्ता नास्ति। तर्हि एते उपदेशाः यदा एतेषां धातूनां सूत्राणां गणसूत्राणां अथवा गुणादिसूत्राणि वार्तिकानि लिङ्गानुशासनवाक्यानि सूत्रे क्वचित् आगमः वर्तते, प्रत्ययः वर्तते, आदेशः वर्तते इति एतेषाम् उच्चारणस्थानं यदा ते आचार्याः तत्र तत्र लिखितवन्तः उच्चारितवन्तः तदा तस्मिन् स्थले तत्स्थलं भवति उपदेशः। यदि प्रत्ययः अथवा आदेशः धातुः वा आनीय प्रक्रियायां योज्यते रूपसाधनार्थं तदा तन्मध्ये कानिचन परिवर्तनानि भवन्ति। यदा परिवर्तनं भवति तदा पुनः इत्संज्ञा कर्तव्या इति न। तस्मात् उपदेशे इति तदापि उक्तमस्ति, अधुनापि वदामि। तेषु उपदेशेषु यदि क्वचित् अच् अस्ति स यदि अनुनासिकः स्यात् तर्हि तस्य इत् संज्ञा कर्तव्या। अच् विषये इदमेकमेव सूत्रमस्ति, अन्यत् सूत्रं नास्ति। अन्यानि सूत्राणि सन्ति तत्र एतत् सूत्रद्वयं हलन्त्यं हलन्त्यं न विभक्तौ तु स्मः इति यत् सूत्रद्वयमस्ति। हलन्त्यम् इति अन्ते विद्यमानस्य हलः इत्संज्ञां करोति। तेन क्वचित् क्वचित् अनिष्टापत्तिः आगता तद्वारणाय यद्यपि अन्त्यः हल् अस्ति तथापि विभक्तौ यदि अन्त्यः हल् लब्धः तर्हि स यदि तवर्गः सकारः मकारो वा स्यात् तर्हि तस्य इत्संज्ञा न कर्तव्या। एकेन इत्संज्ञा आनीता, द्वितीयेन अंशतः वारिता इति एवं रूपेण सूत्रद्वयम् अत्र अस्ति। परन्तु हलन्त्यम् इति सूत्रम् अन्त्यस्य हलः इत्संज्ञां करोति। क्वचित् आदीनाम् अपि कर्तव्या। तदा तदर्थम् इदं सूत्रम् आदिर् ईटु डवः आदौ विद्यमानाः ईटु डु इति एते तेषाम् इत्संज्ञा। प्रत्ययस्य आदिः यदि शकारः स्यात् उपदेशे तस्य इत्संज्ञा। प्रत्ययस्य आदि यदि च वर्गः ट वर्गः स्यात् तस्य इत्संज्ञा। एवञ्च प्रत्ययस्य आदिः लकारः शकारः क वर्गः तद्धित प्रत्ययान् विहाय अन्यत्र तस्य इत्संज्ञा। तर्हि संक्षेप सारांशः कः आगतः इति चेत् आदौ प्रत्ययस्य वा भवतु यस्य कस्यापि वा भवतु आदिः विद्यमाना ये टु डु एतेषाम् इत्संज्ञा। प्रत्ययस्य आदेः शकारस्य प्रत्ययस्य आदेः च वर्गस्य ट वर्गस्य तद्धित प्रत्ययान् विहाय प्रत्ययस्य आदेः लकारस्य शकारस्य क वर्गस्य च इत्संज्ञा भवतु इति एकं समग्रं वाक्यं वयं कर्तुं शक्नुमः। यद्यपि अत्र चत्वारि सूत्राणि सन्ति तथापि यदि एकं वाक्यं परिच्छेदः रच्यते तर्हि किम् आयाति इति चेत् यत्र कुत्रापि यदि आदिः उपदेशे यत्र कुत्रापि यदि आदिः इ टु डु वर्तते तर्हि एतेषाम् संज्ञा भवतु। प्रत्ययस्य आदिः शकारः च वर्गः ट वर्गः तद्धित प्रत्ययान् विहाय अन्यत्र
लकार शकार कवर्गाः एतेषाम् इत्संज्ञा भवति इति एकं वाक्यं निष्पद्यते इति अत्र अवधेयम्। तर्हि अयम् अस्य सारः संक्षेपः वर्तते। तत्र च अन्ते उक्तम् इत्संज्ञा कृता किं प्रयोजनं किं सिद्ध्यति इत्संज्ञया तदर्थम् इदं सूत्रम् आगतं तस्य इतः तस्य लोपः तस्य इतः लोपः तस्य अर्थात् अधुना अत्र विभक्ति विपरिणामः जातः। क्रमेण सूत्राणि सन्ति किल अष्टाध्याय्यां तत्र अन्ते लिखितं तस्य लोपः इति लिखितं परन्तु कस्य तस्य इति कस्य कुत्र परामर्शः स्यात् तस्य इति उपरि किम् अस्ति यस्य लोपः स्यात् सूत्रे तु तस्य इति अनेन इदं सर्वनाम गृहीतं परन्तु तस्य विशेष्यं किम् तस्मात् उपरिष्टात् इत् इति अनुवर्तते। अत्र अस्माभिः एतत् किं तत् इदं यत् एतानि सूत्राणि अत्र आलोचितानि तत्र एकं प्रधानं कार्यमासीत् तत् प्रधानं कार्यं भवति कथम् अनुवृत्त्यादिकं भवति इत्यस्यापि दर्शनं। तस्मात् यथा अत्र उपदेशे सर्वत्र अनुवर्तते विभक्तौ तत् इतः परं न अनुवर्तते परन्तु प्रत्ययस्य तस्य अनुवृत्तिः वर्तते आदिः तस्य अनुवृत्तिः वर्तते इत् इत्यस्य सर्वत्र अनुवृत्तिः वर्तते इति एवं रूपेण अनुवर्तनं भवति। पाणिनिः तत्र चिह्नं करोति स्वरितेनाधिकार इति किमपि सूत्रमस्ति स्वरितचिह्नं तत्र करोति तेन इदं बोद्धव्यम् इतः परम् अयम् अधिकारः वर्तते अर्थात् इदं पदम् अग्रे अधिकृतमस्ति अथवा अनुवृत्तिः भवति क्वचित् अधिकारः उच्यते क्वचित् अनुवृत्तिः वर्तते अधिकार अनुवृत्त्योः कः भेदः इति चेत् अधिकारः स्वस्थाने कार्यं न करोति अत्र तु इत्संज्ञा अत्र कार्यं स्वस्थाने कार्यं करोति तस्मात् अधिकारः इति वक्तुं न शक्यम्। अधिकारस्य कः किं लक्षणं कृतं स्वस्थाने अर्थबोधशून्यत्वे सति स्वस्थाने अर्थं न बोधयति परन्तु अग्रिमसूत्रेषु यदा तत्र तत्र संलग्नः भवति अधिकारः तदा तत्र अर्थकरणे सौकर्यं जनयति अर्थं करोति भवति। तर्हि तस्य लोपः तर्हि उपरिष्टात् इत् इति पदम् अनुवर्तते तत्रापि अस्माभिः इदं दृष्टं यत् यथावश्यकम् इत् इति पदस्य विभक्ति वचनादि विपरिणामः कर्तव्यः तच्च कृतम्। अत्र एकः अच् अस्ति तस्य इत्संज्ञा भवति एकः हल् अस्ति अन्त्यः तस्य इत्संज्ञा भवति अत्र तुस्माः नैके सन्ति तस्मात् तुस्माः एते हलः तेषाम् इत्संज्ञा इति इतः ते इतः भवन्ति ईटुडवः बहुवचनं तस्मात् इतः इति प्रथमा बहुवचनं कृतम्। अत्र आदयः इत्यपि कर्तव्यमस्ति परन्तु तद् अनुवृत्त्यर्थं तथैव स्थापितं मुनिना भवतु। शः इति एकः एव वर्तते तस्मात् इत् इति एकवचनं पुनः चुटु द्वौ स्तः तस्मात् इतौ यदि वयं लघुसिद्धान्तकौमुदीं पश्यामः तत्रापि प्रत्ययस्य आदि चुटु इतौ स्तः इत्येवं वृत्तिः द्रष्टुं शक्या भवतु। प्रत्ययस्य आदि अत्र लशकु पाणिनिमुनिना अत्र लशकु इति नपुंसकलिङ्गे एकवचनं कृतमस्ति तत्र तथा द्वन्द्वसमासः वर्तते द्वन्द्वसमासः विकल्पेन समाहारद्वन्द्वः भवति सर्वोऽपि द्वन्द्वः विकल्पेन समाहारद्वन्द्वः भवितुमर्हति तस्मात् मुनिना अत्र समाहारद्वन्द्वसमासः कृतः तस्मात् नपुंसकलिङ्गे एकवचनम् अत्र वर्तते भवति। आदिः इति अनुवर्तते तर्हि आदिः यदस्ति तदपि अत्र आदि इति कर्तव्यम् आदिलशकु इति आवश्यकमस्ति यतोहि लशकु इति एकवचनमस्ति नपुंसकलिङ्गी वर्तते तर्हि आदिपदं यदा नपुंसकलिङ्गे प्रयोक्तव्यं तदा तस्य आदि इति यदा विशेषणत्वेन आदि गृह्यते यदि आदिशब्दः विशेष्यत्वेन आदिः आरम्भः इति अर्थे भवति तदा तु आदिः इत्येव स्यात् आदिः लशकु परन्तु आदौ विद्यमानः इति विशेषणत्वेन प्रयोगः आदिशब्दस्य क्रियते तदा तु आदिलशकु इति भवितुम् अर्हति तस्मात् लशकु अत्र एकवचनमस्ति तस्मात् इत् इति एकवचनं वर्तते। अधुना तस्य कस्य लोपः इति चेत् यः इत् वर्तते तस्य लोपः
तर्हि तस्य इति अत्र षष्ठी वर्तते। षष्ठी बलात् इत इति पदस्य अस्माभिः षष्ठी कर्तव्या। तस्य इतः यथा तस्य तस्य जनस्य तस्य जनस्य बाणः, तस्य रामस्य बाणः तद् यथा भवति तद्वदत्र तस्य इतः, इतः इति षष्ठ्याम् एकवचनम् इति बोद्धव्यं। षष्ठ्येकवचनम् इदं यदि यथा इदं लिखितमस्ति तदिदं बोधयति, इदं षष्ठ्येकवचनम्। इदं षष्ठ्येकवचनं तस्य इतः एवञ्च लोपः तत्र वर्तते इति एवं रूपेण। तर्हि अस्य अर्थः कः भवति? यः इत्संज्ञकः तस्य लोपः। यदि सामान्यतः प्रारम्भिककाले संस्कृते अर्थकरणे क्लेशः भवति तर्हि तत्र एवं वक्तुं शक्नुमः, यः इत्संज्ञकः तस्य लोपः। एवं तर्हि किञ्चित् स्पष्टं भवति। तस्य इतः लोपः इत्यस्यैव अयं इतोपि सरलभाषया अर्थः यः इत्संज्ञकः तस्य लोपः। अधुना प्रश्नः भवति, तस्य लोपः इति किम्? तस्य लोपः इति इदं किं भोः? तस्य किञ्चित् विचारः अधुना क्रियते। तस्य लोपः इति किम्? अत्रैव किञ्चित् स्थानं करोमि। अत्र तदर्थं पाणिनिमुनिना एकं सूत्रं कृतम्। अदर्शनं दर्शनं लोपः इति सूत्रमस्ति। अदर्शनं लोपः। लोपः इत्यनेन किं बोद्धव्यम्? अदर्शनम्। अत्र इदं किञ्चित् आलोच्यमस्ति यत् भाषायाः व्यवहारः कथं। तर्हि भाष्यते अनया इति भाषा, यया भाषणं क्रियते, उच्चारणं क्रियते, वाक्प्रयोगः क्रियते, तर्हि भाषणम् अथवा वैखरी या वाक् भवति, वैखरी वाक् भवति, तया भाषणम् अर्थात ध्वनिना प्रकटनम्, ध्वनि द्वारा प्रकटनम्। यथा अहम् अधुना ध्वनि प्रयोगं करोमि, शब्दं करोमि, तर्हि शब्देन ध्वनिना प्रकटनं भाषणम्। तर्हि भाषायाः प्रयोगः कथम् इति चेत् अहम् अत्र वदामि उच्चारणम्। भाषायाः प्रयोगं करोमि इति अहं किम् अत्र करोमि? उच्चारणं करोमि। श्रोता किं करोति? श्रवणम्। श्रवणं करोति। तर्हि उच्चारणं श्रवणम् इति रूपेण भाषाप्रयोगः वर्तते। वक्ता वक्ति उच्चारयति, श्रोता शृणोति इति एवं भाषाप्रयोगः। अपरः पक्षः वर्तते लेखनं। यदि कश्चित् लेखनं करोति तर्हि अपरः पठनम् अथवा वाचनं करोति एवं। परन्तु लेखनं तु अत्र यथा अहम् अत्र तु मुखेन शब्दोच्चारणं करोमि, परन्तु सम्मुखे अहं लेखनमपि करोमि। लेखनकाले मया अत्र यदि मुखेन न वदामि तर्हि अत्र अहं किं करोमि? इदमेकं चिह्नं वर्तते, ल वर्णस्य कृते इदं चिह्नम्, अकारस्य कृते इदं चिह्नं, खकारस्य कृते इदं चिह्नम्। एतानि सर्वाणि चिह्नानि सन्ति। इदं चिह्नं यत्किमपि भवितुमर्हति। यदा ब्राह्मी लिपिः आसीत् तदानीम् एतानि चिह्नानि भिन्नानि आसन्। सम्प्रत्यपि भारते हिंदी प्रदेशं महाराष्ट्रं च विहाय अन्यत्र सर्वत्र एतानि चिह्नानि भिन्नानि सन्ति। वङ्गभाषायाम्, उत्कलभाषायां, दक्षिणभारतीयभाषासु चिह्नानि भिन्नानि सन्ति। परन्तु ध्वनिस्तु स एव। ल इत्यस्य चिह्नं भिन्नं स्यात् तथापि ध्वनिः स एव भवति। तस्मात् चिह्नं न भाषा।
एतानि लिखितानि अक्षराणि तानि चिह्नानि न भाषा भाषा प्रकटनाय सौकर्यम् आवहन्ति एतानि चिह्नानि तावदेव अत्र अस्ति तस्मात् लेखनम् इति पक्षः सामान्यतः अत्र अस्माभिः न गृह्यते उच्चारणं श्रवणम् इत्येव तर्हि कस्यापि वर्णस्य उच्चारणं कृतं चेत् श्रोता यदि समीपे स्यात् तर्हि श्रवणं तु कुर्यादेव अन्यथा कर्णपिधानं वा कुर्यात् तस्मात् पाणिनिमुनिना यत् सूत्रं प्रणीतमस्ति अदर्शनं लोपः तस्य अर्थः यदा क्रियते प्रसक्तस्य अदर्शनं लोपः इति तत्र अर्थः कृतः अस्ति तस्य यः अर्थः वर्तते लघुसिद्धान्तकौमुद्यादिग्रन्थेषु पश्यामः चेत् प्रसक्तस्य अदर्शनं लोपसंज्ञं स्यात् इति लिखितं भवति अथवा लोपः स्यात् लोपसंज्ञं स्यात् इति अस्ति अयमस्ति अर्थः प्रसक्तस्य अदर्शनं लोपसंज्ञं स्यात् वर्णाकारः पर्याप्तोऽस्ति किल अयं यः वर्णानाम् आकारः वर्तते सः पठने पर्याप्तः इति मन्ये तत्र अधुना प्रसक्तस्य अदर्शनं प्रसक्तस्य अत्र भाषा प्रकरणं वर्तते प्रकरणं तु भाषा एव अस्ति तस्मात् भाषायां प्रसक्तः कः अथवा प्रसक्तं किम् इति प्रश्नः मन्दं मन्दम् भाषायां किं प्रसक्तं भवति कस्यचित् उच्चारणं प्रसक्तं भवति अर्थात् पाणिनिमुनिना अत्र व्याकरणे पाणिनिमुनिना वार्तिककारेण पतञ्जलिना वा त्रिषु केनचित् मुनिना किमपि तदानीम् उक्तं लिखितं वा तर्हि यद् उक्तं लिखितं वा तत् तेषाम् उच्चारणं तैः कृतमस्ति तस्य तस्य अधुना वयं पुनः उच्चारणं कुर्मः यदा व्याकरणं पठामः पाठयामः तदा तैः उच्चारितस्य पुनः उच्चारणं कुर्मः तेषामेव उच्चारणम् इदं नास्ति अधुना तेषाम् उच्चारणं तैः तदानीं कृतं तदधुना नास्ति अधुना अस्माभिः उच्चार्यते तर्हि तैः उच्चारितस्य अधुना उच्चारणं प्रसक्तमस्ति यदि पाणिनिः क्वचित् एवं करोति डू कृञ् इति लिखति अथवा डू पचस् डुपचस् इति धातुं लिखति तर्हि अत्र वयं किं पश्यामः यत् पाणिनिमुनिना अत्र एवम् उच्चारणं कृतमस्ति अथवा सौजस् मौट् इत्यादिकम् अस्ति तत् सूत्रं दीर्घमस्ति तस्य किञ्चित् अंशं गृह्णीमः सु औ जस् औट् इत्यादि रूपेण वर्तते शस् अति एकम् एकं गृह्णीमः इति एवं रूपेण तत्र अन्तः वर्तते एतत् सर्वं पाणिनेः उच्चारणम् अधुना मम कः प्रसङ्गः इति चेत् मयापि इदमेव उच्चारणीयम् अहं तत्र परिवर्तनं कथं करोमि पाणिनिना उच्चारितं तद् मयापि कर्तव्यं मया कर्तव्यम् इत्यस्य कः अर्थः इति चेत् यत्र यत्र प्रयोगस्थलं स्यात् अधुना तु उच्चारणमस्ति परन्तु प्रयोगस्थलं किम् इति चेत् व्याकरणे प्रक्रियाकाले कृ धातोः ग्रहणं पच धातोः ग्रहणं सु प्रत्ययस्य ग्रहणं तत्कर्तव्यं तत्र योगः यथा राम इति शब्दः स्यात् तर्हि रामशब्दात् परं रामशब्दः वर्तते ततः परं सु प्रत्ययस्य प्रयोगः कर्तव्यः वर्तते अम् प्रत्ययस्य प्रयोगः कर्तव्यः वर्तते इति प्रसङ्गः वर्तते प्रक्रियायाम् एवञ्च अन्ततो गत्वा अत्र रामः इति पदं निष्पादनीयम् अस्ति इति अस्ति प्रसङ्गः रामः इति पदनिष्पत्त्यर्थं मया काचित् प्रक्रिया कर्तव्या तदा पाणिनिना यदुच्चारितं तद् मया उच्चारणीयम् अस्ति इति मम प्रसङ्गः वर्तते
अधुना अस्मिन् प्रसंगे किम् आयाति इति चेत् पाणिनिना यद् उच्चारितं तद् अत्र मया ग्राह्यम्। पाणिनिना यद् उच्चारितं तद् ग्राह्यम् इति आपतति। यदि वयं किञ्चित् अग्रे सरामः चेत् तत्र यदि पाणिनिना उच्चारितं तथैव गृहीतं तर्हि रामसु इत्येव तिष्ठेत्। परन्तु प्रक्रियार्थं किम् आवश्यकमस्ति? राम सु इत्यस्मात् परं तत् यः उकारः वर्तते सः अपसारणीयः अस्ति। यः अयम् अनुनासिकः उकारः अस्ति सः त्याज्यः वर्तते, तदा एव रामः इति पदनिष्पत्तिः स्यात्। परन्तु पाणिनिना उ इति तत्र उच्चारितं तस्य ग्रहणम् अधुना कर्तव्यम् आपतति यदि तस्य त्यागार्थं किमपि वचनं नास्ति। यदि उकारस्य अथवा यदि अपरम् अपरम् एकं स्थलं स्वीकुर्मः, राम ततः परं सु औ जस् इति स्थलं स्वीकुर्मः, एतत् स्थलोदयद्वयमस्ति। यदि अत्र किमपि वचनं नास्ति ऊकारस्य त्यागार्थम् अथवा अत्र यः जश् वर्तते तत्र जकारस्य त्यागार्थं किमपि वचनं नास्ति चेत् तत् तथैव तिष्ठेत्। तर्हि पाणिनिना जस् इति उच्चारितमस्ति, तत्र जकारः अस्ति एव, प्रकरणे अस्ति, उच्चारणे अस्ति। तर्हि जकारः प्रसक्तः वर्तते। जकारः प्रसक्तः वर्तते। जकारः पाणिनेः उच्चारणवशात् तत्र अस्ति, तस्य तथा विद्यमानत्वमेव प्रसक्तत्वं, सः प्रसक्तः अस्ति। अधुना सः अनिष्टः वर्तते, तस्य त्यागः कर्तव्यः। त्यागार्थं किमपि वचनम् आवश्यकं, तद्विना तस्य अपसारणं न सम्भवति। तस्य यद् अपसारणं सः तत्र न ग्राह्यः, तस्य अग्रहणं तस्य अग्रहणम् अथवा तस्य त्यागः अथवा तस्य अदर्शनं। परन्तु अदर्शनम् इति पदे काचित् समस्या वर्तते। का इति चेत् ध्वनेः दर्शनं न भवति। शब्दः शब्दः अथवा ध्वनिः ध्वनिः तस्य दर्शनं न भवति। ध्वनिः ध्वनौ दर्शनयोग्यता नास्ति। जगति कोऽपि ध्वनिं न पश्यति। तर्हि अत्र जकारस्य उच्चारणं प्रसक्तमस्ति। यदि अहम् उच्चारणं करोमि तथापि न कोऽपि पश्यति, यदि उच्चारणं न करोमि तथापि न पश्यति, तर्हि ध्वनिदर्शनं तु न भवति। तस्मात् ध्वनेः अदर्शनमेव अस्ति सर्वदा। तर्हि दर्शनपदेन अत्र किम् अपेक्षितम् इति चेत् दृश्यधातु यथा दृशिर्प्रेक्षणे वर्तते तद्वत् सामान्यज्ञानेऽपि वर्तते। तर्हि तस्य ज्ञानं न भवतु। तर्हि तस्य ज्ञानं कथं न कस्य न भवतु? श्रोतुः न भवतु, उच्चारयितुः वा न भवतु। कस्य ज्ञानं न भवतु? यः उच्चारणं करोति तस्य ज्ञानं न भवतु, अथवा यः शृणोति तस्य ज्ञानं न भवतु। यदि उच्चारणकर्ता उच्चारणं कुर्यात् तर्हि श्रोता तु शृणुयादेव, तस्य विकल्पः नास्ति। तस्मात् सः अहम् अधुना भवता उच्चारितं शब्दं श्रोतुं नेच्छामि, भवान् उच्चारयतु, अहं भवान् जस् इति वदतु, अहम् अस् इत्येव श्रोष्यामि इति तत्र विकल्पः नास्ति। स तथा कर्तुं न शक्नोति। तर्हि अत्र अग्रहणं त्यागः अदर्शनम् इत्यस्य अर्थः उच्चारणाभावः। उच्चारणं न कर्तव्यम्। उच्चारणं न कर्तव्यम् इत्यर्थः आयाति। तर्हि प्रसक्तस्य अदर्शनम् इत्यस्य अर्थः प्रसक्तस्य उच्चारणाभावः यदा भवति तदा किं वक्तव्यम्? अयम् उच्चारणाभावः यः वर्तते तस्य लोपः इति नाम। यथा जस् जस् इति वर्तते। अहं यदि जस् इति अनुक्त्वा अस् इति वदामि, केवलम् अस् इति वदामि, तदा मया जकारस्य उच्चारणं न कृतम्, उच्चारणाभावः कृतः। परन्तु वयमिदं जानीमः यत् अत्र जस् अस्ति, परन्तु मया जकारः त्यक्तः, न उच्चारितः, जकारस्य उच्चारणाभावः कृतः। ईदृशः या उच्चारणाभावः
तदा जनाः वदेयुः अथवा तत् स किं वक्तव्यम्, अयं यः त्यागः सः लोपः अस्ति इति, जकारस्य लोपः जातः, ईदृशम् अदर्शनम् उच्चारणाभावः लोपः इति संज्ञा देया। अर्थात् परन्तु अत्र यत् प्रसक्तशब्दः वर्तते तत्र किमपि तात्पर्यम् अस्ति। यदा जस् इति शब्दः वर्तते तत्र अहम् अस् इति वा वदामि, जस् इति वा वदामि, परन्तु अन्ये नैके वर्णाः सन्ति, तान् अहं न उच्चारयामि। यथा आ इ उ ऋ लृ इति अन्ये नैके स्वराः व्यञ्जनानि सन्ति, अन्येषाम् उच्चारणं न जातं। यदा अहं राम इति वदामि तदा र आ म अ विसर्गः इति पञ्चवर्णाः एव मया उच्चार्यन्ते, अन्ये सर्वेपि वर्णाः अवशिष्टाः, तर्हि तेषामपि उच्चारणाभावः खलु। येषाम् उच्चारणं सम्भवति तेषाम् उच्चारणं मया न कृतं, तर्हि रामः इति यदा अहं वदामि तदानीम् अनुच्चारितानाम् अन्येषां सर्वेषां वर्णानां लोपः जातो वा इति आपतति। तथा न, तर्हि कस्य उच्चारणाभावः लोपः, यस्य कस्यापि उच्चारणाभावः लोपः चेत् अहं मौनं तिष्ठामि चेत्, उच्चारणमेव न करोमि चेत् वर्णानां लोपः भवति इति वक्तव्यम् आपतति। अथवा अहं रामः इति वदामि चेत् अन्ये नैके वर्णाः सन्ति, तेषां मया उच्चारणाभावः कृतः, न न उच्चारितानि, तर्हि तेषाम् उच्चारणस्य अभावस्तु अस्ति एव। तस्मात् अयमपि उच्चारणाभावः लोपः इति वक्तव्यः वा, तन्न। तस्मादुक्तं प्रसक्तस्य, प्रसक्तस्यैव उच्चारणाभावः लोपः इति वक्तव्यं। तर्हि प्रसक्तः इत्यस्य कः अर्थः इति चेत् तत्र प्रकरणे वर्तते तथापि न उच्चारितः। यथा मया राम इति वक्तव्यं, जनाः जानन्ति, परन्तु रामः इति न उक्तं, तत्र र आ इति अनयोः त्यागः कृतः, मः इति उच्चारितं, तदा मया र आ इति अनयोः उच्चारणाभावः कृतः। यद्यपि र आ इति तत्र आसीत् तथापि न कृतं, तदा प्रसक्तस्य प्रकरणे स्थितस्य मया उच्चारणं न कृतं, तदा लोपः कृतः। यथा हिन्द्यादिभाषायां जना यथा व्याकरणम् इति वक्तव्ये, व्याकरणम् इति वक्तव्ये ते वदन्ति व्याकरणम् इति भाषन्ते, व्याकरणम् इति भाषन्ते, हिंदी भाषायाम् एवं वदन्ति। तर्हि अत्र वस्तुतः व्याकरणशब्दे ककारात् परम् अकारः अस्ति, ककारात् परम् अकारस्तु वर्तते, परन्तु तथापि ते किं कुर्वन्ति, यथा व्याक क क अ र अ ण अ म इति एवं वर्णाः सन्ति किल व्याकरणपदे। तर्हि अत्र ककारात् परम् अकारस्तु अस्ति, परन्तु उच्चारणकाले ते जनाः प्रमादवशात् किं कुर्वन्ति, व्याकरणम् इति वदन्ति। तदा किं जातम्, अयम् अकारः यः तत्र प्रकरणे अस्ति तस्य उच्चारणाभावः जातः। ईदृशः उच्चारणाभावः एव लोपः इति वक्तव्यम् इति, अत्र लोपः जातः इति वक्तुं शक्यते। तद्वद् अत्र यः प्रकरणे वर्तते, प्रसक्तः वर्तते, प्रसक्तशब्दविषये इतोपि किञ्चित् वदामि। यथा कुत्रचित् यानेन गन्तव्यमस्ति, इदं यानं तत् स्थानके चतुर्वादने स्यात् इति तत्र लिखितमस्ति। अस्माभिः यानस्य आरक्षणं कृतं, तदा तत्र लिखितमस्ति चतुर्वादने अस्मात् स्थानात् इदं यानं गमिष्यति, तत्र भवता गन्तव्यं, तदा आरोहणं कर्तव्यं चतुर्वादने। तर्हि नियमानुसारं चतुर्वादने तद्यानं तत्र अपेक्षितं। तत्र गत्वा अहं पश्यामि यानं नास्ति। यानं नास्ति चेत् किं वदिष्यामि, इदं यानं नास्ति, परन्तु अन्यानि बहूनि यानानि सन्ति, किं तानि अपि न सन्ति इति वदामि वा अहं, तद्यानं नास्ति, तद्यानं नास्ति, तद्यानं नास्ति, जगति विद्यमानानि बहूनि यानानि, किमपि यानं नास्ति तथा अहं वदामि वा, नैव। अहं वदामि इदं यानं नास्ति। कुतः इति चेत् तत् प्रकरणे आसीत्, तस्य तथा प्रसङ्गः आसीत्, तद्यानं तदानीं प्रसक्तम् आसीत्, तैः तत् तथा निर्दिष्टम् आसीत्, तस्मात् तदेव यानं प्रसक्तम्।
अन्यानि यानानि चतुर्वादने प्रसक्तानि स्युः परन्तु मम तत्र विषयः नास्ति मया तत्र आरक्षणादिकं न कृतं तद्विषये अहं न वदामि। अथवा आकाशे चन्द्रः वर्तते, अ, पौर्णिमा अस्ति तस्मात् रात्रौ चन्द्रस्तु स्यादेव सम्पूर्णः चन्द्रः स्यात् परन्तु केचिन् मेघाः सन्ति सर्वत्र मेघाः न सन्ति आकाशे क्वचित् क्वचित् सन्ति। मध्ये मध्ये मेघाः यदा गच्छन्ति तदा चन्द्रदर्शनं न भवति। अ, कश्चित् जनः गृहे स्थितः रात्रौ उत्थाय बहिरागतः आकाशं पश्यति चन्द्रः नास्ति। हम पौर्णिमा वर्तते चन्द्रः नास्ति। तदा स चिन्तयति किं जातं भोः चन्द्रः न दृश्यते। तर्हि चन्द्रः लुप्तः। चन्द्रः कथं लुप्तः? इदं चन्द्रस्य अदर्शनं पौर्णमास्यां चन्द्रः प्रसक्तः वर्तते रात्रौ। तस्य यदा दर्शनं न भवति तदा चन्द्रः मेघेन लुप्तः इति प्रसक्तस्य अदर्शनम्। अमावास्यां चन्द्रः प्रसक्त एव नास्ति। पौर्णमास्यां चन्द्रः रात्रौ प्रसक्तः वर्तते तस्य यदि दर्शनं न भवति तर्हि तादृशस्य प्रसक्तस्य अदर्शनम् इति। तर्हि एवं रूपेण प्रसक्तशब्दविषये किञ्चित् बोद्धव्यं। तादृशस्य प्रसक्तस्य अत्र प्रसक्तिः का इति चेत् पाणिनिमुनिना अथवा त्रिभिः आचार्यैः मुनित्रयेण उच्चारितत्वमेव प्रसक्तत्वं वर्तते। यथा डोक्रे इति पाणिनिना उच्चारितं तर्हि डु प्रसक्तः वर्तते, यकारः प्रसक्तः वर्तते। डुपचस् इत्यत्र डु प्रसक्तः, पच् इत्यत्र अकारः प्रसक्तः, शकारः प्रसक्तः। अथवा सु औजस् इत्यत्र सु इत्यत्र उकारः प्रसक्तः, जकार। वस्तुतः सर्वेपि प्रसक्ताः एव। डुक्र इत्यत्र डु कृ ञ सर्वे प्रसक्ताः परन्तु केचित् त्याज्याः सन्ति केचित् ग्राह्याः सन्ति। तर्हि डुक्र इत्यत्र डु त्यज्यते, ञ त्यज्यते, केवलं कृ इत्येव गृह्यते। तर्हि ईदृशं अ, ईदृशः उच्चारणाभावः एव ग्रहणाभावः तदेव अदर्शनम् इति उक्तं तस्य लोपः इति संज्ञा भवति इति एव अत्र बोद्धव्यं। तस्मात् तस्य लोपः इति लोपः कर्तव्यः इत्यस्य अर्थः तस्य अदर्शनं कर्तव्यं, तस्य उच्चारणाभावः कर्तव्यः, तस्य ग्रहणं न कर्तव्यं। तस्मात् अत्र ग्रहणं न कर्तव्यं चेत् किं कर्तव्यम् इति चेत् यथा रामजस् वर्तते जकारस्य चुटु इत्यनेन प्रत्ययस्य आदिः च वर्गः ट वर्गः इत्संज्ञकः भवति। तर्हि चुटु इत्यनेन जकारस्य इत्संज्ञा जाता। तदा इत्संज्ञा भवति चेत् इत्संज्ञकस्य लोपः कर्तव्यः। तर्हि राम ततः परं यदि जकारस्य लोपः क्रियते तदा अस् इति लभ्यते। अधुना अत्र यदि पश्यामः तर्हि किं जातं? जकारस्य इत्संज्ञा जाता, तस्य लोपः इति सूत्रेण तस्य लोपः जातः, तस्य अग्रहणं जातम्। अग्रे ग्रहणं नास्ति, जकारः उपरि एव वर्तते, अधः न आनीतः। इतः परम् अग्रे प्रक्रिया करिष्यते। तेन रामाः इति अथवा जस् रामः इति रूपस्य निष्पत्तिः स्यात् इति एवं यद्वर्तते। अत्र यत् कृतं जकारस्य यः अयं त्यागः कृतः स त्यागः एव अग्रहणम् अथवा लोपः, लोपसंज्ञा। लोपसंज्ञा कर्तव्या इत्यस्य अर्थः केवलम् अस्य लोप इति संज्ञा कर्तव्या तन्न, तस्य उच्चारणाभावः कर्तव्यः, तदा वक्तव्यम् अधुना लोपः इति। अन्यथा कि लोप इति संज्ञा तो कृता परन्तु त्यागः न कृतः तन्न। त्यागः कर्तव्यः, तादृशत्यागः एव लोपः इति कथ्यते। एवं कश्चित् प्रश्नश्चित् ग्रहीतुं शक्यते? किञ्चित् कालः अवशिष्टोऽस्ति। नास्ति।